ृहदुदरमशेषं भूतिरूपं पुराणं अमरवर सुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशं विघ्नराजं नमामि श्री महागणपतये नमः मनोरथान् प्रार्थयामि अथ देवता प्रार्थना नमः शिवाभ्यां नवयौवनाभ्यां परस्वराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषवेतनाभ्यां नमो नमः शंकर पार्वतीभ्यां गंगा तरंग रमणीय जटातलापं गौरी निरंतर विभूषित वामभागं नारायण प्रियमनंग मदापहारं वाराणसीपुरपतिं भज विश्वनाथं श्री काशी विश्वेश्वराय नमः आरोग्यं पद्मबन्धुर्वितरतु नितरां संपदं श्रीधरश्मिः भोलाभं भूमिपुत्रस्वकलगुणयुतां वाग्विभूतिं च सौम्यः सौभाग्यं देवमन्त्रे रिपुभरशमनं भार्गवशौर्यमार्गिः दीर्घायुः सैंहिकेजो विपुलजनजषः केतुराचन्द्रतारम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभं मे स्तु ग्रहाः कुर्वन्तु मङ्गलम् आदित्यादि नवग्रह देवताभ्यो नमः वसुदेवसुतं देवं कंसचाणूरमर्दनम् देवके परमानन्दं कृष्णं वन्दे जगद्गुरुम् यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवाने धर्मधर्मम् मातर्मे मधुकैटभग्निमहिषप्राणापहारोद्यमे हेलालम्बितधूम्रलोचनवधेः चण्डमुण्डार्दिनी निःशेषे धृतरक्तबीजतनुते नित्ये निशुम्भापहे शुम्भध्वं सिरिनाशयाशि दुरितं दुर्गे नमस्तेऽम्बिके अभी गणपति होमम में पूर्णाहुति हो जाता है बसा बसा छे कुमारच्छिद्रामन्तवाः सर्गाः अपाचिरतमदृतानि विश्वाः मित्रा वरुणा सचे छे ोत्थानन्दिवाकरजिम् पृथिव्या वै स्वाधरमृता च जातमग्निम् कवितुम् सम्राजमधुभिञ्जनानाभासन्नाभात्रञ्जनयम् च देवाः या फलिनीर्याः फलाः पुष्पायाश्च पुष्पिणीः उद्घाटन उत्सव ले।